अथ सप्तमोऽध्यायः। श्रीभगवानुवाच यदाथ मां महाभाग तच्चिकीर्षितमेव मे ब्रह्मा भवो लोकपालाः स्वर्वा सम्मेऽभिकाङ्क्षिणः मया निष्पादितं ह्यत्र देवकार्यमशेषतः यदर्थमवतीर्णोऽहमंशेन ब्रह्मणार्थितः कुलं वैशापनिर्दग्धं नङ्क्ष्यत्यन्योन्यविग्रहात् समुद्रः सप्तमेऽह्न्येतां पुरीं च प्लावयिष्यति यर्ह्येवायं मया त्यक्तो लोकोऽयं नष्टमङ्गलः भविष्यत्यचिरात् साधो कलिनापि निराकृतः न वस्तव्यं त्वयैवेह मया त्यक्ते महीतले जनो धर्मरुचिर्भद्र भविष्यति कलौ युगे त्वं तु सर्वं परित्यज्य स्नेहं स्वजनबन्धुषु मय्यावेश्य मनः सम्यक् समदृग्विचरस्वगाम् यदिदं मनसा वाचा चक्षुर्भ्यां श्रवणादिभिः नश्वरं गृह्यमाणं च विद्धि मायामनोमयम् पुंसो युक्तस्य नानार्थो भ्रमः सगुणदोषभाक् कर्मा कर्म विकर्मेति गुणदोषधियोभिधा तस्माद्युक्तेन्द्रियग्रामो युक्तचित्त इदं जगत् आत्मनीक्षस्व विततमात्मानं मय्यधीश्वरे ज्ञानविज्ञानसंयुक्त आत्मभूतशरीरिणाम् आत्मानुभवतुष्टात्मानान्तरायैर्विहन्यसे दोषबुद्ध्यो भयातीतो निषेधान्न निवर्तते गुणबुद्ध्या च विहितं न करोति यथार्भकः सर्वभूतसुहृच्छान्तो ज्ञानविज्ञाननिश्चयः पश्यन्मदात्मकं विश्वं न विपद्येत वै पुनः। श्रीशुक उवाच इत्यादिष्टो भगवता महाभागवतो नृप उद्धवः प्रणिपत्याह तत्त्वजिज्ञासुरच्युतम् उद्धव उवाच योगेश योगविन्यास योगात्मन्योगसम्भव निःश्रेयसाय मे प्रोक्तस्त्यागः सन्न्यासलक्षणः त्यागोऽयं दुष्करो भूमन् कामानां विषयात्मभिः सुतरां त्वयि सर्वात्मन्न भक्तैरिति मे मतिः सोऽहं ममाहमिति मूढमतिर्विगाढस्त्वन्मायया विरचितात्मनि सानुबन्धे तत्त्वञ्जसा निगदितं भवता यथाहं संसाधयामि भगवन्ननुषाधिभृत्यम् सत्यस्य ते स्वदृश आत्मन आत्मनोऽन्यं वक्तारमीश विबुधेष्वपि नानुचक्षे सर्वे विमोहितधियस्तव मायये मे ब्रह्मादयस्तनुभृतो बहिरर्थभावाः तस्माद्भवन्तमनवद्यमनन्तपारं सर्वज्ञमीश्वरमकुण्ठविकुण्ठधिष्ण्यम् निर्वीणधीरहमुहवृजिनाभितप्तो नारायणं नरसखं शरणं प्रपद्ये। श्रीभगवानुवाच प्रायेण मनुजा लोके लोकतत्त्वविचक्षणाः समुद्धरन्ति ह्यात्मानमात्मनैवाशुभाषयात् आत्मनो गुरुरात्मैव पुरुषस्य विशेषतः यत्प्रत्यक्षानुमानाभ्यां श्रेयोऽसावनुविन्दते पुरुषत्वे च मां धीराः साङ्ख्ययोगविशारदाः आविस्तरां प्रपश्यन्ति सर्वशक्त्युपबृंहितम् एकदवित्रिचतुष्पादो बहुपादस्तथा पदः बह्व्यः सन्ति पुरः सृष्टास्तासां मे पौरुषी प्रिया अत्र मां मार्गयन्त्यद्धा युक्ता हेतुभिरीश्वरम् गृह्यमाणैर्गुणैर्लिङ्गैरग्राह्यमनुमानतः अत्राप्युदाहरन्तीममितिहासं पुरातनम् अवधूतस्य संवादं यदो रमिततेजसः अवधूतं द्विजं कञ्चिच्चरन्तमकुतो भयम् कविं निरीक्ष्य तरुणं यदुः पप्रच्छ धर्मवित् यदुरुवाच कुतो बुद्धिरियं ब्रह्मन्न कर्तुः सुविशारदा यामासाद्य भवाल्लोकं विद्वांश्चरति बालवत् प्रायो धर्मार्थकामेषु विवित्सायां च मानवाः हेतुनैव समीहन्ते आयुषो यशसः श्रियः त्वं तु कल्पः कविर्दक्षः सुभगोऽमृतभाषणः न कर्ता नेहसे किञ्चिज्जडोन्मत्तपिशाचवत् जनेषु दह्यमानेषु कामलोभदवाग्निना न तप्यसेऽग्निना मुक्तो गङ्गाम्भस्थ इव द्विपः त्वं हि नः पृच्छतां ब्रह्मन्नात्मन्यानन्दकारणम् ब्रूहि स्पर्शविहीनस्य भवतः केवलात्मनः
श्रीभगवानुवाच यदुनैवं महाभागो ब्रह्मण्येन सुमेधसा पृष्टः सभाजितः प्राह प्रश्रयावनतं द्विजः। ब्राह्मण उवाच सन्ति मे गुरवो राजन् बहवो बुद्ध्युपाश्रिताः यतो बुद्धिमुपादाय मुक्तोटामीह तान् शृणु। पृथिवी वायुराकाशमापोऽग्निश्चन्द्रमा रविः कपोतो जगरः सिन्धुः पतङ्गो मधुकृद्गजः मधुहा हरिणो मीनः पिङ्गलाकुररोर्भकः कुमारी शरकृत्सर्प ऊर्णनाभिः सुपेशकृत् एते मे गुरवो राजंश्चतुर्विंशतिराश्रिताः शिक्षावृत्तिभिरेतेषामन्वशिक्षमिहात्मनः यतो यदनुशिक्षामि यथा वानाहुषात्मज तत्तथा पुरुषव्याघ्रनिबोध कथयामि ते। भूतैराक्रम्यमाणोऽपि धीरो दैववशानुगैः तद्विद्वान्न चलेन्मार्गादन्वशिक्षं क्षितेर्व्रतं शश्वत्परार्थ सर्वेहः परार्थैकान्तसम्भवः साधुः शिक्षेत भूभृत्तो नगशिष्यः परात्मतां प्राणवृत्त्यैव सन्तुष्येन्मुनिर्नैवेन्द्रियप्रियैः ज्ञानं यथा न नश्येत नावकीर्येत वाङ्मनः विषयेष्वाविशन्योगी नानाधर्मेषु सर्वतः गुणदोषव्यपेतात्मा न विषज्येत वायुवत् पार्थिवेष्विह देहेषु प्रविष्टस्तद्गुणाश्रयः गुणैर्न युज्यते योगी गन्धैर्वायुरिवात्मदृक् अन्तर्हितश्च स्थिरजङ्गमेषु ब्रह्मात्मभावेन समन्वयेन व्याप्त्या व्यवच्छेदमसङ्गमात्मनो मुनिर्नभस्त्वं विततस्य भावयेत् तेजोबन्नमयैर्भावैर्मेघाद्यैर्वायुनेरितैः न स्पृश्यते नभस्तद्वद् कालसृष्टैर्गुणैः पुमान् स्वच्छः प्रकृतितः स्निग्धो माधुर्यस्तीर्थभूर्नृणां मुनिः पुनात्यपां मित्रमीक्षोपस्पर्शकीर्तनैः तेजस्वी तपसा दीप्तो दुर्धर्षोदरभाजनः सर्वभक्षोऽपि युक्तात्मा नादत्ते मलमग्निवत् क्वचिच्छन्नः क्वचित् स्पष्ट उपास्यः श्रेय इच्छतां भुङ्क्ते सर्वत्र दातॄणां दहन् प्रागुत्तराशुभं स्वमायया सृष्टमिदं सदसल्लक्षणं विभुः प्रविष्ट ईयते तत्तत्स्वरूपोऽग्निरिवैधसि विसर्गाद्याः श्मशानान्ता भावा देहस्य नात्मनः कलानामिव चन्द्रस्य कालेनाव्यक्तवर्त्मना कालेन ह्योघवेगेन भूतानां प्रभवाप्ययौ नित्यावपि न दृश्येते आत्मनोऽग्निर्यथार्चिषां गुणैर्गुणानुपादत्ते यथा कालं विमुञ्चति न तेषु युज्यते योगी गोभिर्गा इव गोपतिः बुध्यते स्वेन भेदेन व्यक्तिस्थ इव तद्गतः लक्ष्यते स्थूलमतिभिरात्मा चावस्थितोऽर्कवत् नातिस्नेहः प्रसङ्गो वा कर्तव्यः क्वापि केनचित् कुर्वन् विन्देत सन्तापं कपोत इव दीनधीः कपोतः कश्चनारण्ये कृतनीडो वनस्पतौ कपोत्या भार्यया सार्धमुवास कतिचित् समाः कपोतौ स्नेहगुणितहृदयौ गृहधर्मिणौ दृष्टिं दृष्ट्याङ्गमङ्गेन बुद्धिं बुद्ध्या बबन्धतुः शय्यासनाटनस्थानवार्ता क्रीडाशनादिकं मिथुनीभूय विस्रब्धौ चेरतुर्वनराजिषु यं यं वाञ्छति सा राजंस्तर्पयन्त्यनुकम्पिता तं तं समनयत्कामं कृच्छ्रेणाप्यजितेन्द्रियः कपोति प्रथमं गर्भं गृह्णति काल आगते अण्डानि सुषुवे नीडे स्वपत्युः सन्निधौ सति तेषु काले व्यजायन्त रचितावयवा हरेः शक्तिभिर्दुर्विभाव्याभिः कोमलाङ्गतनुरुहाः प्रजाः पुपुषतुः प्रीतौ दम्पती पुत्रवत्सलौ शृण्वन्तौ कूजितं तासां निर्वृतौ कलभाषितैः तासां पतत्रैः सुस्पर्शैः कूजितैर्मुग्धचेष्टितैः प्रत्युद्गमैरदीनानां पितरौ मुदमापतुः स्नेहानुबद्धहृदयावन्योन्यं विष्णुमायया विमोहितौ दीनधियौ शिशून् पुपुषतुः प्रजाः एकदा जग्मतुस्तासामन्नार्थं तौ कुटुम्बिनौ परितः कानने तस्मिन्नर्थिनौ चेरतुश्चिरं दृष्ट्वा तान् लुब्धकः कश्चिद् यदृच्छातो वनेचरः जगृहे जालमातत्य चरतः स्वालयान्तिके
कपोतश्च कपोती च प्रजा पोषे सदोत्सुकौ गतौ पोषणमादाय स्वनीडमुपजग्मतुः कपोती स्वात्मजान् वीक्ष्य बालकाञ्जालसंवृतान् तानभ्यधावत् क्रोशन्ति क्रोशतो भृशदुःखिता सा सकृत्स्नेहगुणिता दीनचित्ता जमायया स्वयं चाबध्यतशि च बद्धान् पश्यन्त्यपस्मृतिः कपोतश्चात्मजान् बद्धान् आत्मनोऽप्यधिकान् प्रियान् भार्यां चात्मसमां दीनो विललापाति दुःखितः अहो मे पश्यतापायमल्पपुण्यस्य दुर्मतेः अतृप्तस्याकृतार्थस्य गृहस्त्रैवर्गिको हतः अनुरूपानुकूला च यस्य मे पतिदेवता शून्ये गृहे मां सन्त्यज्य पुत्रैश्वर्याति साधुभिः सोऽहं शून्ये गृहे दीनो मृतदारो मृतप्रजः जिजीविषे किमर्थं वा विदुरो दुःखजीवितः तांस्तथैवावृताञ्छिग्भिर्मृत्युग्रस्तान् विचेष्टतः स्वयं च कृपणः शिक्षु पश्यन्नप्यबुधोपतत् तं लब्ध्वा लुब्धकः क्रूरः कपोतं गृहमेधिनं कपोतकान् कपोतीं च सिद्धार्थः प्रययौ गृहम् एवं कुटुम्ब्य शान्तात्मा द्वन्द्वा रामः पतत्रिवत् पुष्णन् कुटुम्बं कृपणः सानुबन्धो वसीदति यः प्राप्य मानुषं लोकं मुक्तिद्वारमपावृतं गृहेषु खगवत्सक्तस्तमारूढच्युतं विदुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 7मोऽध्यायः।